श्रीविष्णवे नमः। अथ श्री विष्णुपञ्जरस्तोत्रम्। ॐ अस्य श्री विष्णुपञ्जरस्तोत्रमन्त्रस्य नारदऋषिः, अनुष्टुप् छन्दः, श्रीविष्णुः परमात्मा देवता, अहं बीजं, सोऽहं शक्तिः। ॐ ह्रीं कीलकं। मम सर्वदेहरक्षणार्थं पाठे विनियोगः। ध्यानं परमं परसमात् प्रकृतेरनादिमेकं निविष्टं बहुधा गुहायां सर्वालयं सर्वचराचरस्थं नमामि विष्णुं जगदेकनाथम्। ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनं त्रिपुरं दहमानस्य हरस्य ब्रह्मणोदितं तदहं सम्प्रवक्ष्यामि आत्मरक्षाकरं नृणाम्। पादौ रक्षतु गोविन्दो जङ्घे चैवति विक्रमः। ऊरू मे केशवः पातु कटिं चैव जनार्दनः। नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः। उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः। वामपार्श्वं तथा विष्णुर्दक्षिणं मधुसूदनः। बाहु वै वासुदेवश्च हृदये दामोदरस्तथा। कण्ठं रक्षतु वाराह कृष्णश्च मुखमण्डलम्। माधवः कर्णमूले तु हृषीकेशश्च नासिके। नेत्रे नारायणो रक्षेत् ललाटं गरुडध्वजः। कपोलौ केशवो रक्षेत् वैकुण्ठः सर्वतो दिशां। श्रीवत्साङ्कश्च सर्वेषा मङ्गानां रक्षको भवेत्। पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा। दक्षिणे नारसिंहश्च नैऋत्यां माधवोऽवतु। पुरुषोत्तमो मे वारुण्यां वायव्यां च जनार्दनः। गदाधरस्तु कौबेर्या मीशान्यां पातु केशवः। आकाशे च गदा पातु पाताले च सुदर्शनः। सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः। विष्णुपञ्जरविष्टोऽहं विचरामि महीतले। राजद्वारे पथे घोरे सङ्ग्रामे शत्रुसङ्कटे। नदीषु चौरणे चैव चौरव्याघ्रभयेषु च। डाकिनीप्रेतभूतेषु भयं तस्य न जायते। रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर। रक्षन्तु देवतः सर्वा ब्रह्मविष्णु महेश्वरः। जले रक्षतु वाराह स्थले रक्षतु वामनः। अटव्यां नारसिंहश्च सर्वतः पातु केशवः। दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमः। पन्थानं दुर्गमं रक्षेत् सर्वमेव जनार्दनः। रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पगः। स्त्रीहन्ता बालघाती च सुरापो वृषलीपतिः। मुच्यन्ते सर्वपापेभ्यो यः पठेन्नात्र संशयः। अपुत्रो लभते पुत्रं धनार्थी लभते धनं। विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम्। आपदो हरते नित्यं विष्णुस्तोत्रार्थसम्पदा। यस्त्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमं। मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति। गोसहस्रफलं तस्य वाजपेय शतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः। सर्वकामं लभेत्तस्य पठनान्नात्र संशयः। जले विष्णुः स्थले विष्णुर्विष्णुः पर्वतमस्तके ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत्। श्रीर्विष्णुः कमलासारङ्गी लक्ष्मी वैकुण्ठनायकः पद्मालया चतुर्बाहु क्षीराब्धितनयाच्युतः। इन्दिरा पुण्डरीकाक्षा रमा गरुडवाहनः भार्गवीशेषपर्यङ्को विशालाक्षी जनार्दनः। स्वर्णाङ्गी वरदो देवी हरेरिन्दुमुखीं प्रभुः सुन्दरी नरकध्वंसी लोकमाता मुरान्तकः। भक्तप्रिया दानवारिः अम्बिका मधुसूदनः वैष्णवी देवकी पुत्रो रुक्मिणी केशिमर्दनः। वरलक्ष्मी जगन्नाथः कीरवाणी हलायुधः नित्या सत्यव्रतो गौरी शौरिः कान्ता सुरेश्वरः। नारायणी हृषीकेशः पद्महस्ता त्रिविक्रमः माधवी पद्मनाभश्च स्वर्णवर्णानिरीश्वरः। सती पीताम्बरः शान्ता वनमाली क्षमानगः जयप्रदा बलिध्वंसी वसुधा पुरुषोत्तमः। राज्यप्रदाखिलाधारो माया कंसविदारणः महेश्वरी महादेवो परमा पुण्यविग्रह। रमा मुकुन्दः सुमुखी मुचुकुन्दवरप्रदः वेदवेदाब्धिजा माता सुरूपार्केन्दुलोचनः। पुण्याङ्गना पुण्यपादो पावनी पुण्यकीर्तनः विश्वप्रिया विश्वनाथो वाग्रूपी वासवानुजः। सरस्वती स्वर्णगर्भो गायत्री गोपिकाप्रियः यज्ञरूपा यज्ञभोक्ता भक्ताभीष्टप्रदा गुरुः। स्तोत्रक्रिया स्तोत्रकारः सुकुमारी सवर्णकः मानिनी मन्दरधरो सावित्री जन्मवर्जितः। मन्त्रगोप्त्री महेश्वासो योगिनी योगवल्लभः जयप्रदा जयकरः रक्षित्री सर्वरक्षकः। अष्टोत्तरशतं नाम्नां लक्ष्म्या नारायणस्य च यः पठेत् प्रातरुत्थाय सर्वदा विजयी भवेत्। परमं परसमात् प्रकृतेरनादि मेकं निविष्टं बहुधा गुहायां सर्वालयं सर्वचराचरस्थं नमामि विष्णुं जगदेकनाथम्। ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनम् त्रिपुरं दहमानस्य हरस्य ब्रह्मणोदितं तदहं सम्प्रवक्ष्यामि आत्मरक्षाकरं नृणाम्। पादौ रक्षतु गोविन्दो जङ्घे चैवति विक्रमः। ऊरू मे केशवः पातु कटिं चैव जनार्दनः। नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः। उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः। वामपार्श्वं तथा विष्णुर्दक्षिणं मधुसूदनः। बाहू वै वासुदेवश्च हृदय दामोदरस्तथा। कण्ठं रक्षतु वाराह कृष्णश्च मुखमण्डल। माधवः कर्णमूले तु हृषीकेशश्च नासिके। नेत्रे नारायणो रक्षेत् ललाटं गरुडध्वजः। कपोलौ केशवो रक्षेत् वैकुण्ठः सर्वतो दिशां। श्रीवत्साङ्कश्च सर्वेषां मङ्गानां रक्षको भवेत्। पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा। दक्षिणे नारसिंहश्च नैऋत्यां माधवोऽवतु। पुरुषोत्तमो मे वारुण्यां वायव्यां च जनार्दनः। गदाधरस्तु कौबेर्या मीशान्यां पातु केशवः। आकाशे च गदा पातु पाताले च सुदर्शन। सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः। विष्णुपञ्जरविष्टोऽहं विचरामि महीतले। राजद्वारे पथे घोरे सङ्ग्रामे शत्रुसङ्कटे। नदीषु चौरणे चैव चौरव्याघ्रभयेषु च। डाकिनी प्रेतभूतेषु भयं तस्य न जायते। रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर। रक्षन्तु देवताः सर्वा ब्रह्मविष्णु महेश्वरः। जले रक्षतु वाराह स्थले रक्षतु वामनः। अटव्यां नारसिंहश्च सर्वतः पातु केशवः। दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमः। पन्थानं दुर्गमं रक्षेत् सर्वमेव जनार्दनः। रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पगः। स्त्रीहन्ता बालघाती च सुरापो वृषलीपतिः। मुच्यन्ते सर्वपापेभ्यो यः पठेन्नात्र संशयः। अपुत्रो लभते पुत्रं धनार्थी लभते धनं। विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम्। आपदो हरते नित्यं विष्णुस्तोत्रार्थसम्पदा। यस्त्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमं। मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति। गोसहस्रफलं तस्य वाजपेय शतस्य च। अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः। सर्वकामं लभेत्तस्य पठनान्नात्र संशयः। जले विष्णुः स्थले विष्णुर्विष्णुः पर्वतमस्तके। ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत्। श्रीर्विष्णुः कमलासारङ्गी लक्ष्मी वैकुण्ठनायकः। पद्मालया चतुर्बाहु क्षीराब्धितनयाच्युतः। इन्दिरा पुण्डरीकाक्षा रमा गरुडवाहनः। भार्गवीशेषपर्यङ्को विशालाक्षी जनार्दनः। स्वर्णाङ्गी वरदो देवी हरेरिन्दुमुखीं प्रभुः। सुन्दरी नरकध्वंसी लोकमाता मुरान्तकः। भक्तप्रिया दानवारिः अम्बिका मधुसूदनः। वैष्णवी देवकी पुत्रो रुक्मिणी केशिमर्दनः। वरलक्ष्मी जगन्नाथः कीरवाणी हलायुधः। नित्या सत्यव्रतो गौरी शौरिः कान्ता सुरेश्वरः। नारायणी हृषीकेशः पद्महस्ता त्रिविक्रमः। माधवी पद्मनाभश्च स्वर्णवर्णानिरीश्वरः। सती पीताम्बरः शान्ता वनमाली क्षमानगः। जयप्रदा बलिध्वंसी वसुधा पुरुषोत्तमः। राज्यप्रदाखिलाधारो मायाकंसविदारणः। महेश्वरी महादेवो परमा पुण्यविग्रह। रमामुकुन्दः सुमुखी मुचुकुन्दवरप्रदः। वेदवेदाब्धिजा माता सुरूपार्केन्दुलोचनः। पुण्याङ्गना पुण्यपादो पावनी पुण्यकीर्तनः। विश्वप्रिया विश्वनाथो वाग्रूपी वासवानुजः। सरस्वती स्वर्णगर्भो गायत्री गोपिकाप्रियः। यज्ञरूपा यज्ञभोक्ता भक्ताभीष्टप्रदा गुरुः। स्तोत्रक्रिया स्तोत्रकारः सुकुमारी सवर्णकः। मानिनी मन्दरधरो सावित्री जन्मवर्जितः। मन्त्रगोप्त्री महेश्वासो योगिनी योगवल्लभः। जयप्रदा जयकरः रक्षित्री सर्वरक्षकः। अष्टोत्तरशतं नाम्नां लक्ष्म्या नारायणस्य च यः पठेत् प्रातरुत्थाय सर्वदा विजयी भवेत्। परमं परसमात् प्रकृतेरनादि मेकं निविष्टं बहुधा गुहायां सर्वालयं सर्वचराचरस्थं नमामि विष्णुं जगदेकनाथम्। ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनम्। त्रिपुरं दहमानस्य हरस्य ब्रह्मणोदितं तदहं सम्प्रवक्ष्यामि आत्मरक्षाकरं नृणाम्। पादौ रक्षतु गोविन्दो जङ्घे चैवति विक्रमः। ऊरू मे केशवः पातु कटिं चैव जनार्दनः। नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः। उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः। वामपार्श्वं तथा विष्णुर्दक्षिणं मधुसूदनः। बाहू वै वासुदेवश्च हृदय दामोदरस्तथा। कण्ठं रक्षतु वाराह कृष्णश्च मुखमण्डलम्। माधवः कर्णमूले तु हृषीकेशश्च नासिके। नेत्रे नारायणो रक्षेत् ललाटं गरुडध्वजः। कपोलौ केशवो रक्षेत् वैकुण्ठः सर्वतो दिशां। श्रीवत्साङ्कश्च सर्वेषां मङ्गानां रक्षको भवेत्। पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा। दक्षिणे नारसिंहश्च नैऋत्यां माधवोऽवतु। पुरुषोत्तमो मे वारुण्यां वायव्यां च जनार्दनः। गदाधरस्तु कौबेर्या मीशान्यां पातु केशवः। आकाशे च गदा पातु पाताले च सुदर्शनः। सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः। विष्णुपञ्जरविष्टोऽहं विचरामि महीतले। राजद्वारे पथे घोरे सङ्ग्रामे शत्रुसङ्कटे। नदीषु चौरणे चैव चौरव्याघ्रभयेषु च। डाकिनी प्रेतभूतेषु भयं तस्य न जायते। रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर। रक्षन्तु देवतः सर्वा ब्रह्मविष्णु महेश्वरः। जले रक्षतु वाराह स्थले रक्षतु वामनः। अटव्यां नारसिंहश्च सर्वतः पातु केशवः। दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमः। पन्थानं दुर्गमं रक्षेत् सर्वमेव जनार्दनः। रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पगः। स्त्रीहन्ता बालघाती च सुरापो वृषलीपतिः। मुच्यन्ते सर्वपापेभ्यो यः पठेन्नात्र संशयः। अपुत्रो लभते पुत्रं धनार्थी लभते धनं विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम्। आपदो हरते नित्यं विष्णुस्तोत्रार्थसम्पदा। यस्त्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमं मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति। गोसहस्रफलं तस्य वाजपेय शतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः। सर्वकामं लभेत्तस्य पठनान्नात्र संशयः। जले विष्णुः स्थले विष्णुर्विष्णुः पर्वतमस्तके। ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत्। श्रीर्विष्णुः कमलासारङ्गी लक्ष्मी वैकुण्ठनायकः। पद्मालया चतुर्बाहु क्षीराब्धितनयाच्युतः। इन्दिरा पुण्डरीकाक्षा रमा गरुडवाहनः। भार्गवीशेषपर्यङ्को विशालाक्षी जनार्दनः। स्वर्णाङ्गी वरदो देवी हरेरिन्दुमुखीं प्रभुः। सुन्दरी नरकध्वंसी लोकमाता मुरान्तकः। भक्तप्रिया दानवारिः अम्बिका मधुसूदनः। वैष्णवी देवकी पुत्रो रुक्मिणी केशिमर्दनः। वरलक्ष्मी जगन्नाथः कीरवाणी हलायुधः। नित्या सत्यव्रतो गौरी शौरिः कान्ता सुरेश्वरः। नारायणी हृषीकेशः पद्महस्ता त्रिविक्रमः। माधवी पद्मनाभश्च स्वर्णवर्णा निरीश्वरः। सती पीताम्बरः शान्ता वनमाली क्षमानगः। जयप्रदा बलिध्वंसी वसुधा पुरुषोत्तमः। राज्यप्रदाखिलाधारो माया कंसविदारणः। महेश्वरी महादेवो परमा पुण्यविग्रह। रमा मुकुन्दः सुमुखी मुचुकुन्दवरप्रदः। वेदवेदाब्धिजा माता स्वरूपार्केन्दुलोचनः। पुण्याङ्गना पुण्यपादो पावनी पुण्यकीर्तनः। विश्वप्रिया विश्वनाथो वाग्रूपी वासवानुजः। सरस्वती स्वर्णगर्भो गायत्री गोपिकाप्रियः। यज्ञरूपा यज्ञभोक्ता भक्ताभीष्टप्रदा गुरुः। स्तोत्रक्रिया स्तोत्रकारः सुकुमारी सवर्णकः। मानिनी मन्दरधरो सावित्री जन्मवर्जितः। मन्त्रगोप्त्री महेश्वासो योगिनी योगवल्लभः। जयप्रदा जयकरः रक्षित्री सर्वरक्षकः। अष्टोत्तरशतं नाम्नां लक्ष्म्या नारायणस्य च। यः पठेत् प्रातरुत्थाय सर्वदा विजयी भवेत्। परमं परसमात् प्रकृतेरनादि मेकं निविष्टं बहुधा गुहायां। सर्वालयं सर्वचराचरस्थं नमामि विष्णुं जगदेकनाथम्। ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम्। उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनम्। त्रिपुरं दहमानस्य हरस्य ब्रह्मणोदितं। तदहं सम्प्रवक्ष्यामि आत्मरक्षाकरं नृणाम्। पादौ रक्षतु गोविन्दो जङ्घे चैव त्रिविक्रमः। ऊरू मे केशवः पातु कटिं चैव जनार्दनः। नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः। उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः। वामपार्श्वं तथा विष्णुर्दक्षिणं मधुसूदनः। बाहू वै वासुदेवश्च हृदये दामोदरस्तथा। कण्ठं रक्षतु वाराह कृष्णश्च मुखमण्डलम्। माधवः कर्णमूले तु हृषीकेशश्च नासिके। नेत्रे नारायणो रक्षेत् ललाटं गरुडध्वजः। कपोलौ केशवो रक्षेत् वैकुण्ठः सर्वतो दिशां। श्रीवत्साङ्कश्च सर्वेषा मङ्गानां रक्षको भवेत्। पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा। दक्षिणे नारसिंहश्च नैऋत्यां माधवोऽवतु। पुरुषोत्तमो मे वारुण्यां वायव्यां च जनार्दनः। गदाधरस्तु कौबेर्या मीशान्यां पातु केशवः। आकाशे च गदा पातु पाताले च सुदर्शन। सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः। विष्णुपञ्जरविष्टोऽहं विचरामि महीतले। राजद्वारे पथे घोरे सङ्ग्रामे शत्रुसङ्कटे। नदीषु चौरणे चैव चौरव्याघ्रभयेषु च। डाकिनीप्रेतभूतेषु भयं तस्य न जायते। रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर। रक्षन्तु देवताः सर्वा ब्रह्म विष्णु महेश्वरः। जले रक्षतु वाराह स्थले रक्षतु वामनः। अटव्यां नारसिंहश्च सर्वतः पातु केशवः। दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमः। पन्थानं दुर्गमं रक्षेत् सर्वमेव जनार्दनः। रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पगः। स्त्रीहन्ता बालघाती च सुरापो वृषलीपतिः। मुच्यन्ते सर्वपापेभ्यो यः पठेन्नात्र संशयः। अपुत्रो लभते पुत्रं धनार्थी लभते धनं। विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम्। आपदो हरते नित्यं विष्णुस्तोत्रार्थसम्पदा। यस्त्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमं। मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति। गोसहस्रफलं तस्य वाजपेय शतस्य च। अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः। सर्वकामं लभेत्तस्य पठनान्नात्र संशयः। जले विष्णुः स्थले विष्णुर्विष्णुः पर्वतमस्तके। ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत्। श्रीर्विष्णुः कमलासारङ्गी लक्ष्मी वैकुण्ठनायकः। पद्मालया चतुर्बाहु क्षीराब्धितनयाच्युतः। इन्दिरा पुण्डरीकाक्षा रमा गरुडवाहनः। भार्गवीशेषपर्यङ्को विशालाक्षी जनार्दनः। स्वर्णाङ्गी वरदो देवी हरेरिन्दुमुखीं प्रभुः। सुन्दरी नरकध्वंसी लोकमाता मुरान्तकः। भक्तप्रिया दानवारिः। अम्बिका मधुसूदनः। वैष्णवी देवकी पुत्रो रुक्मिणी केशिमर्दनः। वरलक्ष्मी जगन्नाथः कीरवाणी हलायुधः। नित्या सत्यव्रतो गौरी शौरिः कान्ता सुरेश्वरः। नारायणी हृषीकेशः पद्महस्ता त्रिविक्रमः। माधवी पद्मनाभश्च स्वर्णवर्णा निरीश्वरः। सती पीताम्बरः शान्ता वनमाली क्षमानघः। जयप्रदा बलिध्वंसे वसुधा पुरुषोत्तमः। राज्यप्रदाखिलाधारो माया कंसविदारणः। महेश्वरी महादेवो परमा पुण्यविग्रह। रमा मुकुन्दः सुमुखी मुचुकुन्दवरप्रदः। वेदवेदाब्धिजा माता सुरूपार्केन्दुलोचनः। पुण्याङ्गना पुण्यपादो पावनी पुण्यकीर्तनः। विश्वप्रिया विश्वनाथो वाग्रूपी वासवानुजः। सरस्वती स्वर्णगर्भो गायत्री गोपिकाप्रियः। यज्ञरूपा यज्ञभोक्ता भक्ताभीष्टप्रदा गुरुः। स्तोत्रक्रिया स्तोत्रकारः सुकुमारी सवर्णकः। मानिनी मन्दरधरो सावित्री जन्मवर्जितः। मन्त्रगोप्त्री महेश्वासो योगिनी योगवल्लभः। जयप्रदा जयकरः रक्षित्री सर्वरक्षकः। अष्टोत्तरशतं नाम्नां लक्ष्म्या नारायणस्य च। यः पठेत् प्रातरुत्थाय सर्वदा विजयी भवेत्।